भ्रान्तः कश्चन बालः पाठशालागमनवेलायां क्रीडितुम् अगच्छत्। किन्तु तेन सह केलिभिः कालं क्षेप्तुं तदा कोऽपि न वयस्येषु उपलभ्यमानः आसीत्। यतः ते सर्वे अपि पूर्वदिनपाठान् स्मृत्वा विद्यालयगमनाय त्वरमाणाः अभवन्। तन्द्रालुः बालः लज्जया तेषां दृष्टिपथमपि परिहरन् एकाकी किमपि उद्यानं प्राविशत्। सः अचिन्तयत्, विरमन्तु एते वराकाः पुस्तकदासाः, अहं तु आत्मानं विनोदयिष्यामि। सम्प्रति विद्यालयं गत्वा भूयः क्रुद्धस्य उपाध्यायस्य मुखं द्रष्टुं नैव इच्छामि। एते निष्कुटवासिनः प्राणिनः एव मम वयस्याः सन्तु इति। अध सः पुष्पोद्यानं व्रजन्तं मधुकरं दृष्ट्वा तं क्रीडितुं 2-3 आह्वयत्। तथापि सः मधुकरः अस्य बालस्य आह्वानं तिरस्कृतवान्। ततः भूयः हठम् आचरति बाले सः मधुकरः अगायत्, वयं हि मधुसङ्ग्रहव्यग्राः इति। तदा सः बालः अलं भाषणेन अनेन मिथ्यागर्वितेन कीटेन इति विचिन्त्य अन्यत्र दत्तदृष्टिः चञ्ज्वा तृणशलाकादिकम् आददानम् एकं चटकमपश्यत्। अवदच्च, अयि चटकपोदा, मानुषस्य मम मित्रं भविष्यसि? एहि क्रीडावः। एतत् शुष्कं तृणं त्यज, स्वादून् भक्ष्यकवलान् ते दास्यामि इति। सः तु मया वडद्रुमस्य शाखायां नीडं कार्यम् इत्युक्त्वा स्वकर्मव्यग्रः अभवत्। तदा खिन्नो बालकः, एते पक्षिणो मानुषेषु न उपगच्छन्ति, तद् अन्वेषयामि अपरं मानुषोचितं विनोदयितारम् इति विचिन्त्य पलायमानं कमपि श्वानम् अवलोकयत्। प्रीतो बालः तम् इत्थं समबोधयत्, रे मानुषाणां मित्रा, किं पर्यटसि अस्मिन् निदाघदिवसे? इदं प्रच्छायशीतलं तरुमूलम् आश्रयस्व, अहमपि क्रीडासहायं त्वामेव अनुरूपं पश्यामि इति। कुक्कुरः प्रत्यवदत्, यो मां पुत्रप्रीत्या पोषयति स्वामिनो गृहे, तस्य रक्षानियोगकारणात् न मया द्रष्टव्यम् ईषदपि इति। सर्वैः एवं निषिद्धः सः बालः भग्नमनोरथः सन् कथमस्मिन् जगति प्रत्येकं स्वकार्यनिमग्नः भवति? न कः अपि अहमिव वृथा कालक्षेपं सहते। नमः एतेभ्यः यैः मे तन्द्रालुदायां कुत्सा समापादिता। अध स्वोचितम् अहमपि करोमि इति विचार्य इदं पाठशालाम् अगच्छत्। ततः प्रभृति सः विद्याव्यसनी भूत्वा महतीं वैदुषीं प्रधां सम्पदं च अलभत।